श्रीकालाश्य महात्म्यम् अद प्रथमोऽध्यायः 31 श्लोकम्। तद्धीरे तपशाकृते मण्डपे विश्वकर्मणा सहस्रसंयुक्ते चन्द्रकान्तशिलामये सिंहासनं पादि तत्र नवरत्नविचित्रितं तनुगण्ड इवेन्द्रस्य चन्द्रिका धवलाम्बरः कम्बले गुरुबीडार्के विस्तृतव्याघ्रचर्मणि उपविष्टं सूतमुनिं शिवध्यानपरायणं भस्मरुद्राक्षमालाभिरलङ्कृतकलेबरं सुप्रसन्नमुखाम्बोजं सर्वशास्त्रविशारदं व्यासशिष्यं महाप्राज्ञं पौराणिकशिखामणिं सर्ववेदार्थविज्ञानसुनिश्चितमहार्दकम् आकदा सेवितुं भक्त्या ऋषयः संसिदव्रताः मुख्यस्थलानि ज्ञातानि प्रष्टुं भूमौ विशेषतः शम्भुभक्तः सदानन्दः सदानन्दप्रभाकरः उग्रवीर्यो महावीर्यो महाकायो महोदरः महायोगी जितक्रोध कैवल्यप्रिय उत्तमः देवनिष्ठो यज्ञनिष्ठस्तपोनिष्ठो महाव्रती देवभक्तः शिवानन्द शिवध्यानपरायणः जलासी जीर्णवर्णासी वायुभक्षकलानिधिः इत्याद्या योगिनः सर्वे शिवभक्त्या प्रचोदिताः अष्टौ सहस्रसंज्ञाता सदाशिवगदोत्सुकाः समाकम्य समाधिस्थं सुदमग्निशमुद्भवम् जयेत्युक्त्वा दण्डवच्च प्रणम्य च पुनः पुनः तत्पादपङ्कजं भक्त्या पङ्कजैपूर्यभूज च सोस्त्रैः सुत्वा महात्मानं बभ्रच्चूपरयामुधा ऋषयः अग्निकुण्डसमुद्भूत भगवन् भक्तवत्सल समस्तशिवधर्मज्ञ सर्ववेदान्तपारक शिवक्षेत्राणि सर्वाणि भुक्तिमुक्ते प्रदानि च मेरुमन्दरकैलास श्रीपर्वतमुगानि च संक्षेपतो विस्तरतो भवता गदितानि च तत्तक्षेत्रस्य माहात्म्यम् अभितत्रे सेव वैभवम् तेषु मुख्यानि सूक्तानि काश्यादीनि स्थलानि च तेषु मुख्यतमं क्षेत्रम् अभ्युक्तं पार्वतीषुतुः अल्पबुद्धिभिरस्भामि स्थानि नावत्कृतानि च उत्तमक्षेत्रमाहात्म्यम् अभितत्विस्मृतं प्रभो तस्माद् विशिष्टं सर्वेषां स्थानानां यन्महत्तरं सिरन्दनं च तत्क्षेत्रं प्रीतितं पार्वतीशयोः शम्भना अधिष्ठितं नित्यं तदेकं वक्तुमर्हसि इति पृष्टो मुनिवरैः श्रोतकारुण्यविग्रहः वक्तुमारभते तेषामुद्धरं ज्ञानसिद्धये सर्वज्ञं साम्बमीशानं देवदेवम् अपं जगद्गुरुं श्रीमन्तं दक्षिणामूर्तिं त्रिनेत्रं चन्द्रशेखरं व्याघ्रशन्मपरीधाङ्गं शुद्धस्फटिकनिर्मलं विद्यामुद्राञ्जवग्निं च हयवयं च भुजैधृतं वीरासने शमासीनं व्याघ्रशर्मावृते शिवम् सर्वाभरणभूषाढ्यं सर्वभूषणभूषितं सनकादिमुनीन्द्राणां ज्ञानतं देशिकोत्तमं योगिभिः सनकाद्यै च सेवितं गणपुङ्गवैः ध्यात्वा तत्पादयुग्मं च विश्वाद्यैर्कृतिभावितं स्मृत्वा क्षेत्रोत्तमं शम्भोर्वक्तुमारभते मुता श्रीसूतः शृणुत्वं ऋषयः सर्वे शिवभक्तिपरायणाः
विशिष्टतमयेकं यत् स्थानं कैलासवासिनः सर्वसौभाग्यतं सत्य चतुर्वर्गबलप्रदं ब्रह्म विष्णु महेन्द्राद्यैः सेवितं स्वपदाब्दये पुरा आनन्दवने कुम्भसम्भवेन महर्षिणा प्रोक्तं तत् विस्तरणेनैव वसिष्ठादिमहात्मना स्कन्देन च पुरा प्रोक्तं तस्मै प्रोक्तं विनाकिना ईशस्य च कुमारस्य भेतो नैव ऋतं द्विजाः तच्छ्रुत्वा गुरुणा चापि मम व्यासेन चेरितम्।